युतं एकं समयं भगवा सावन्त्यं विहरति जेतवने अनाथ पिण्डिकंस आरामे अथ को अन्यतरा देवता अभिङ्कन्ताय रन्तिया अभिङ्कन्तवन्ना केवलकम्पं जेतवनं ओवासिन्वा येन भगवातेनुपसङ्कमि उपसङ्कमिन्वा भगवन्तं अभिवादिन्वा एकमन्तं अन्तासि एकमन्तं पिता कोसा देवता भगवन्तं गाताय अञ्जबासि बहु देवा मनुंसा च मङ्गलानि अचिन्तयं आकङ्कमाना सन्तानं ब्रूहि मङ्गलमुन्तमम् असेवना च बालानं पण्डितानं च सेवना पूजा च पूजनीयानं एतं मङ्गलमुन्तमं पतिरूपदेशवासो च पुम्बे च कत पुण्यता अन्तसम्मापनिधि च एतं मङ्गलमुन्तमं बाहु सञ्चञ्च सिंपञ्च विनयो च सुसिङ्कितो सुभाषिता च या वाचा एतं मङ्गलमुन्तमं माता पितुः पन्थानं पुन्तदारंस सङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुन्तमं दानञ्च धम्मचर्या च ज्ञातकानञ्च सङ्गहो अनवञ्जानि कम्मानि एतं मङ्गलमुन्तमं आरति विरति पापा मञ्जपाना च संयमो अम्पमादो च धम्मेषु एतं मङ्गलमुन्तमं गारवो च निवातो च सन्तुन्ति च कथं युता हालेन दम्म सवनं एतं मङ्गलमुन्तमं हन्ति च सोवचंसता समनानञ्च दंसनं हालेन दम्म साकञ्च एतं मङ्गलमुन्तमं तपो च ब्रह्मचर्याञ्च आर्यसञ्चानदंसनं निम्बानसञ्चिकिरिया च एतं मङ्गलमुन्तमं पुन्तंस लोकधम्मी चिन्तं यंसनकम्पति अशोकं विरजं केमं एतं मङ्गलमुन्तमं एतादिशानि कन्वान स
සම්බන්තම අපරාජිතා සම්බන්ත සොන්තිං ගංචන්ති තං තේසං මංගල මුන්තමං ඒතේන සංච වංජේන ඕතු තේජය මංගලං ඒතේන සංච වංජේන ඕතු තේජය